श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे सप्तषष्टितमः सर्गः। पूर्वजोऽप्युक्तमात्रस्तु लक्ष्मणेन सुभाषितम् सारग्राही महासारम् प्रतिजग्राह राघवः। संनिगृह्य महाबाहुः प्रवृत्तं कोपमात्मनः अवष्टभ्य धनुश्चित्रं रामो लक्ष्मणमब्रवीत्। किं करिष्यावहे वत्स क्व वा गच्छावलक्ष्मणा केनोपायेन गच्छेयं सीतामिति विचिन्तया। तं तथा परितापार्तं लक्ष्मणो राममब्रवीत् इममेव जनस्थानं त्वमन्वेषितुमर्हसि राक्षसैर्बहुभिः कीर्णं नानाद्रुमलतायुतं सन्तीह गिरिदुर्गाणि निर्दराः कन्दराणि च गुहाश्च विविधा घोराः नानामृगगणाकुलाः आवासाः किन्नराणां च गन्धर्वभवनानि च तानि युक्तो मया सार्धं त्वमन्वेषितुमर्हसि त्वद्विधा बुद्धिसम्पन्नाः महात्मानो नरर्षभा आपत्सु न प्रकम्पन्ते वायुवेगैरिवाचलाः। इत्युक्तः तद्वनं सर्वं विचचार स लक्ष्मणः क्रुद्धो रामः शरं घोरं सन्धाय धनुषिक्षुरम्। ततः पर्वतकूटाभं महाभागं द्विजोत्तमं ददर्श पतितं भूमौ क्षतजार्द्रं जटायुषम्। तं दृष्ट्वा गिरिशृङ्गाभं रामो लक्ष्मणमब्रवीत् अनेन सीता वैदेही भक्षिता नात्र संशयः। गृध्ररूपमिदं रक्षः व्यक्तं भवति कानने भक्षयित्वा विशालाक्षीम् आस्ते सीतां यथा सुखम्। येनं वधिष्ये दीप्तास्यैः घोरैर्बाणैरजिह्मगैः। इत्युक्त्वाभ्यपतद्गृध्रं सन्धाय धनुषिक्षुरम् क्रुद्धो रामः समुद्रान्तां कम्पयन्निव मेदिनीम्। तं दीनं दीनया वाचा सफेनं रुधिरं वमन् अभ्यभाषत पक्षीतु रामं दशरथात्मजम्। यामोषधिमिवायुष्मन् अन्वेषसि महावने सा देवी मम च प्राणाः रावणेनोभयं हृतम्। त्वया विरहिता देवी लक्ष्मणेन च राघव ह्रियमाणा मया दृष्टा
रावणेन बलीयसा सीतामभ्यवपन्नोऽहं रावणश्चरणे मया विध्वंसितरथश्चात्र पातितो धरणीतले एतदस्य धनुर्भग्नम् एतदस्य शरावरम् अयमस्य रथो राम भग्नः साङ्ग्रामिको मया अयन्तु सारथिस्तस्य मत्पक्षनिहतो युधि परिश्रान्तस्य मे पक्षौ छित्त्वा खड्गेन रावणः सीतामादाय वैदेहीम् उत्पपात विहायसम् रक्षसा निहतं पूर्वं न मां हन्तुं त्वमर्हसि रामस्तस्य तु विज्ञाय बाष्पपूर्णमुखस्तदा द्विगुणीकृततापार्तः सीतासक्तां प्रियां कथाम् गृध्रराजं परिष्वज्य परित्यज्य महद्धनुः निपपातावशो भूमौ रुरोदसः लक्ष्मणः एकमेकायने दुर्गे निश्वसन्तं कथञ्चन समीक्ष्य दुःखिततरः रामः सौमित्रिमब्रवीत् राज्यं भ्रष्टं वने वासः सीता नष्टा पिता मृतः ईदृशीयं ममालक्ष्मीः निर्दहेदपि पावकम् सम्पूर्णमपि चेदद्य प्रविशेयं महोदधिं सोऽपि नूनं ममालक्ष्म्या विशुष्येत्सरितां पतिः नास्त्यभाग्यतरो लोके मत्तोऽस्मिन् सचराचरे येनेयं महती प्राप्ता मया व्यसनवागुरा अयं पितृवयस्यो मे गृध्रराजो जरान्वितः सेते विनिहतो भूमौ मम भाग्यविपर्ययात् इत्येवमुक्त्वा बहुशः राघवः सह लक्ष्मणः जटायुषं च पस्पर्श्य पितृस्नेहं विदर्शयन् निकृत्तपक्षं रुधिरावसिक्तं स गृध्रराजं परिरभ्य रामः क्व मैथिली प्राणसमाममेति विमुच्य वाचं निपपात भूमौ इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 67तमः सर्गः।